प्रथेतामित्यप्रथेताम् परिद्यावा पृथिवी द्यावा पृथिवी परिपरिद्यावा पृथिवी सद्यो द्यावा पृथिवी परिपरिद्यावा पृथिवी सद्यः द्यावा पृथिवी सद्यो द्यावा पृथिवी द्यावा पृथिवी सद्य इत्येत्वा सद्यो द्यावा पृथिवी द्यावा पृथिवी सद्य इत्वा द्यावा पृथिवी इदित्यावा पृथिवी सद्य इत्वेत्वा सद्यः सद्य इत्वा परिपरीत्वा सद्यः सद्य इत्वा इत्वा परिपरीत्वेत्वा परिलोकान् लोकान् परीत्वेत्वा परिलोकान् परिलोकान् लोकान् परिपरिलोकान् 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 लोकान् परिपरिलोकान् लोकान् परिदिशो दिशः परिलोकान् लोकान् परिदिशः परिदिशो दिशः परिपरिदिशः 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 परिदिशः परिपरिदिशो दिशः परिस्वस्वः परिदिशो दिशः परिस्वः परिस्वस्वः परिपरिस्वः सरिदिस्वः ऋतस्य तन्तुम् तन्तुमृतस्य ऋतस्य तन्तुम् विततम् विततम् तन्तुमृतस्य ऋतस्य तन्तुम् विततम् तन्तुम् विततम् विततम् तन्तुम् तन्तुम् विततम् विसृज्य विसृज्य विततम् तन्तुम् तन्तुम् विततम् विसृज्य विततम् विसृज्य विसृज्य विततम् विततम् विसृज्य तत्तद्विसृज्य विततम् विततम् विसृज्य तत् विततमिति विततम् विसृज्य तत्तद्विसृज्य विसृज्य तदपश्यदपश्यत् तद्विसृज्य विसृज्य तदपश्यत् विसृज्येति विसृज्य तदपश्यदपश्यत् तत्तदपश्यत् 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 तत् अपश्यत् तत्तदपश्यदपश्यत् तदभवदभवत् तदपश्यदपश्यत् तदभवत् तदभवदभवत् तत्तदभवत् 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 तत् अभवत् तत्तदभवदभवत् तदा आसीदासीत् तदभवदभवत् तदा आसीत् तदा आसीदासीत् तत्तदा आसीत् आसीदित्यासीत् सदसस्पतिम् पदिग्र सदसस्पतिमद्भुतमद्भुतम् पदिग्र सदसस्पतिमद्भुतम् पतिमद्भुतमद्भुतम् पतिम् पतिमद्भुतम् प्रियम् प्रियमद्भुतम् पतिम् पतिमद्भुतम् प्रियम् अद्भुतम् प्रियम् प्रियमद्भुतमद्भुतम् प्रियमिन्द्रस्येन्द्रस्य प्रियमद्भुतमद्भुतम् प्रियमिन्द्रस्य प्रियमिन्द्रस्येन्द्रस्य प्रियम् प्रियमिन्द्रस्य काम्यम् काम्यमिन्द्रस्य प्रियम् प्रियमिन्द्रस्य काम्यम् इन्द्रस्य काम्यम् काम्यमिन्द्रस्येन्द्रस्य काम्यम् काम्यमिति काम्यम् सनिम् मेधाम् मेधाग्र सनिग्र सनिम् मेधामयाशिषमयाशिषम् मेधाग्र सनिग्र सनिम् मेधामयाशिषम् मेधामयाशिषमयाशिषम् मेधाम् मेधामयाशिषम् स्वाहा स्वाहायाशिषम् मेधाम् मेधामयाशिषम् स्वाहा अयाशिषम् स्वाहा स्वाहायाशिषमयाशिषम् स्वाहा स्वाहेति स्वाहा निकामे निकामे नो नो निकामे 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 निकामेन पर्जन्यः पर्जन्यो नो निकामे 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 निकामेन पर्जन्यः निकामे निकाम इति निकामे निकामे पर्जन्यः पर्जन्यो नो नः पर्जन्यो वर्षतु वर्षतु पर्जन्यो नो नः पर्जन्यो वर्षतु पर्जन्यो वर्षतु वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलवत्यः फलवत्यो वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलवत्यः वर्षतु फलवत्यः फलवत्यो वर्षतु वर्षतु फलवत्यो नः फलवत्यो वर्षतु वर्षतु फलवत्यो नः फलवत्यो नो नः फलवत्यः फलवत्यो न ओषधय ओषधयो नः फलवत्यः फलवत्यो न ओषधयः
प्रतिफला मद्यः न ओषधय ओषधयो नो न ओषधयः पच्यन्ताम् पच्यन्तामोषधयो नो न ओषधयः पच्यन्ताम् ओषधयः पच्यन्ताम् पच्यन्तामोषधय ओषधयः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्तामोषधय ओषधयः पच्यन्ताम् योगक्षेमः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नो नो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नः योगक्षेमो नो नो योगक्षेमो योगक्षेमो नः कल्पताम् कल्पताम् नो योगक्षेमो योगक्षेमो नः कल्पताम् योगक्षेम इति योगक्षेमः नः कल्पताम् कल्पताम् नो नः कल्पताम् कल्पतामिति कल्पताम् इहावेव गौतमः हरत्वाजावयमेव गौतमोऽयं हरत्वाज इमावेव विश्वामित्रजमदग्नि अयमेव विश्वामित्रोऽयं जमदग्निरिमावेव देसी गौ माता देसी गौ माता के जो दूध निकलते हैं वो अमृत होता है। आजकल लोग विदेशी गौ माता पाल के जो है जहर पी रहे हैं। ये देसी गाय पालना चाहिए। इनके एक कप दूध ही जो है हजारों बीमारी को दूर करने वाला होता है। पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहित प्रज्ञानघन प्रत्यगर्तो ब्रह्मैवाहमस्मि। ओम ब्रह्मैवाहमस्मि। हरिः ओम। Our speaker this evening is His Holiness Sri Vivekananda Saraswati Swami Ji, the Kuladhipati and head of the Gurukul Prabhat Ashram in Meerut, Uttar Pradesh. A Sanskrit Vidwan, the octogenarian Swami Ji is an expert in the four